रागादिरोगान् सततानुशक्तान् अशेषकायप्रसदानशेषान् औत्सुक्यमोहारतितान् जघाना यो पूर्ववैद्याय नमोऽस्तु तस्मै। അഷ്ടാംഗഹൃദയം ചികിത്സാസ്ഥാനം പ്രഥമോ അധ്യായ ജ്വരചികിത്സ. അഥാതോ ജ്വരചികിത്സിതം വ്യാഖ്യാസ്യാമः ഇതി ഹസ്മാഹുരാത്രയാദയോ മഹർഷയः. ആമാശയസ്ഥോ ഹത്വാഗ്നിം സാമോ മാർഗാൻ പിധായ യത് വിദധാതി ദോഷ തസ്മാത് കുർവീത ലംഘനം. ആമാശയസ്ഥോ ഹത്വാഗ്നിം സാമോ മാർഗാൻ പിധായ യത് വിദധാതി ജ്വരം ദോഷ തസ്മാത് കുർവീത ലംഘനം. പ്രാഗ്രൂപേഷു ജ്വരാദൗ വാ ബലം യത്നേന പാലയൻ ബലാധിഷ്ഠാനമാരോഗ്യം ആരോഗ്യാർത്ഥക്രിയാക്രമः. പ്രാഗ്രൂപേഷു ജ്വരാദൗ വാ ബലം യത്നേന പാലയൻ ബലാധിഷ്ഠാനമാരോഗ്യം ആരോഗ്യാർത്ഥക്രിയാക്രമः. ലംഘനേക്ഷഭിദേ ദോഷേ ദീപ്തേऽഗ്നൗ ലാഘവേ സതി സ്വാസ്ഥ്യം ക്ഷുത്രിട്ടുജിപ്പക്തി ബലമോജശ്ച ജായതേ. ലംഘനേക്ഷഭിദേ ദോഷേ ദീപ്തേऽഗ്നൗ ലാഘവേ സതി സ്വാസ്ഥ്യം ക്ഷുത്രിട്ടുജിപ്പക്തി ബലമോജശ്ച ജായതേ. തത്രോത്കൃഷ്ടേ സമുത്ക്ലിഷ്ടേ കഫപ്രായേ ചലേ മലേ സഹൃല്ലാസപ്രസേകന്നദ്വേഷകാസവിഷൂജികേ. തത്രോത്കൃഷ്ടേ സമുത്ക്ലിഷ്ടേ കഫപ്രായേ ചലേ മലേ സഹൃല്ലാസപ്രസേകന്നദ്വേഷകാസവിഷൂജികേ. സദ്യോ ഭുക്തസ്യ സഞ്ജാതേ ജ്വരേ സാമേ വിശേഷദാ വമനം വമനാർഹസ്യ ശസ്തം കുര്യാത്തദന്യഥാ. സദ്യോ ഭുക്തസ്യ സഞ്ജാതേ ജ്വരേ സാമേ വിശേഷദാ വമനം വമനാർഹസ്യ ശസ്തം കുര്യാത്തദന്യഥാ. ശ്വാസാദിസാരസമ്മോഹ ഹൃദ്രോഗവിഷമജ്വരാൻ പിപ്പലീഭിർയുധാൻ ഗാളാൻ കലിംഗേർമധുകേന വാ. ശ്വാസാദിസാരസമ്മോഹ ഹൃദ്രോഗവിഷമജ്വരാൻ പിപ്പലീഭിർയുധാൻ ഗാളാൻ കലിംഗേർമധുകേന വാ. ഉഷ്ണാംഭസാ സമധുനാ പിബേച്ചലവണേന വാ പടോലനിംബകർക്കോട വേത്രപത്രോദകേന വാ. ഉഷ്ണാംഭസാ സമധുനാ പിബേച്ചലവണേന വാ പടോലനിംബകർക്കോട വേത്രപത്രോദകേന വാ. തർപ്പണേന രസേനേക്ഷോർമദ്ദേ കൽപ്പോദിതാനി വാ വമനാനി പ്രയുഞ്ജീത ബലകാലവിഭാഗവിദ്. തർപ്പണേന രസേനേക്ഷോർമദ്ദേ കൽപ്പോദിതാനി വാ വമനാനി പ്രയുഞ്ജീത ബലകാലവിഭാഗവിദ്. കൃതേ കൃതേ വാ വമനേ ജ്വരി കുര്യാദ്വിശോഷണം ദോഷാണാം സമുദീർണാനാം പാചനായ ശമായ ച. കൃതേ കൃതേ വാ വമനേ ജ്വരി കുര്യാദ്വിശോഷണം ദോഷാണാം സമുദീർണാനാം പാചനായ ശമായ ച. ദോഷേണ ഭസ്മനേവാഗ്നൗ ചന്നേനം ന വിഭജ്യതേ തസ്മാദാദോഷപജന ജ്വരിതാനുഭവാസയേ. ദോഷേണ ഭസ്മനേവാഗ്നൗ ചന്നേനം ന വിഭജ്യതേ തസ്മാദാദോഷപജനാത് ജ്വരിതാനുപവാസയേ. തൃഷ്ണകൽപ്പാൽപമുഷ്ണാംബു പിബേദ്വാദകഭജ്വരേ തത്കപം വിലയം നീത്വാ തൃഷ്ണാമാശു നിവർത്തയേത്. തൃഷ്ണകൽപ്പാൽപമുഷ്ണാംബു പിബേദ്വാദകഭജ്വരേ തത്കപം വിലയം നീത്വാ തൃഷ്ണാമാശു നിവർത്തയേത്. ഉദീര്യ ചാഗ്നിം സ്രോതാംസി മൃദുകൃത്യ വിശോധയേത് ലീനപിത്താനിലസ്വേദ शगृन्मूत्रानुलोमनम्। उदीर्य चाग्निं स्रोतांसि मृदुकृत्य विशोधयेत्। लीनपित्तानिलस्वेद शगृन्मूत्रानुलोमनम्। निद्राजाड्यारुजिहरं प्राणानामवलम्बनं विपरीतमदशीतं दोषसङ्घातवर्धनम्। निद्राजाड्यारुजिहरं प्राणानामवलम्बनं विपरीतमदशीतं दोषसङ्घातवर्धनम्। उष्णमेवं गुणत्वेऽपि युञ्जानेकान्तपित्तले उद्रिक्तपित्ते दवधु दाहमोहादिसारिणी। उष्णमेवं गुणत्वेऽपि युञ्जानेकान्तपित्तले उद्रिक्तपित्ते भवतु दाहमोहादिसारिणी। विषमद्योथिते ग्रीष्मे क्षदक्षीणे स्रपित्तिनि घनचन्दनशुण्ड्यम्बु पर्पडोशीरसाधितम्। विषमद्योथिते ग्रीष्मे क्षदक्षीणे स्रपित्तिनि घनचन्दनशुण्ड्यम्बु पर्पडोशीरसाधितम्। शीतं तेभ्यो हितं तोयं पाजनं तृज्वरापहम्। ऊष्मा पित्तादृदे नास्ति ज्वरो नात्यूष्मणा विना। शीतं तेभ्यो हितं तोयं पाजनं तृज्वरापहम्। ऊष्मा पित्तादृदे नास्ति ज्वरो नास्त्युष्मणा विना। तस्मात् पित्तविरुद्धानि त्यजेत् पित्ताधिगेऽधिगं स्नानाभ्यङ्गप्रदेहांश्च परिशेषं च लङ्घनम्। तस्मात् पित्तविरुद्धानि त्यजेत् पित्ताधिगेऽधिगं स्नानाभ्यङ्गप्रदेहांश्च परिशेषं च लङ्घनम्। अजीर्ण इव शूलघ्नं सामे तीव्ररुजिज्वरे न पिबेदौषधं तद्धि भूयमेवाममावहेत्। अजीर्ण इव शूलघ्नं सामे तीव्ररुजिज्वरे न पिबेदौषधं तद्धि भूयमेवाममावहेत्। आमाभिभूतकोष्ठस्य क्षीरं विषमहेरिव सोदर्दपीनसश्वासे जङ्घापर्वास्थिशूलिनी। आमाभिभूतकोष्ठस्य क्षीरं विषमहेरिव सोदर्दपीनसश्वासे जङ्घापर्वास्थिशूलिनी। वादश्लेष्मात्मके स्वेद प्रशस्तः स प्रवर्तयेत्। स्वेदमूत्रश्च कृत्वादान् कुर्यादग्निश्च पाडवम्। वादश्लेष्मात्मके स्वेद प्रशस्तः स प्रवर्तयेत्। स्वेदमूत्रश्च कृत्वादान् कुर्यादग्निश्च पाडवम्। स्नेहोक्तमाचारविधिं सर्वशश्चानुपालयेत्। लङ्घनं स्वेदनं कालो यवाग्वस्तिक्तगोरसः। स्नेहोक्तमाचारविधिं सर्वशश्चानुपालयेत्। लङ्घनं स्वेदनं कालो यवाग्वस्तिक्तगोरसः। मलानां पाजनानि स्युर्यथावस्थं क्रमेण वा शुद्धवादक्षयागन्धु जीर्णज्वरिषु लङ्घनम्। मलानां पाजनानि स्युर्यथावस्थं क्रमेण वा शुद्धवादक्षयागन्धु जीर्णज्वरिषु लङ्घनम्। नेष्यते तेषु हि हिदं शमनं यन्न कर्शनं तत्र सामज्वराकृत्या जानीयादविशोषितम्। नेष्यते तेषु हि हिदं शमनं यन्न कर्शनं तत्र सामज्वराकृत्या जानीयादविशोषितम्। द्विविधोपक्रमज्ञान अवेक्षेद च लङ्घने युक्तं लङ्घितलिङ्गैस्तु तं पेयाभिरुपाचरेत्। द्विविधोपक्रमज्ञान अवेक्षेद च लङ्घने युक्तं लङ्घितलिङ्गैस्तु तं पेयाभिरुपाचरेत्। यथा सौषधसिद्धाभि मण्डपूर्वाभिरादिदा षडहं वा मृदुत्वं वा ज्वरो यावदवाप्नुयात्। यथा सौषधसिद्धाभिः मण्डपूर्वाभिरादिदा षडहं वा मृदुत्वं वा ज्वरो यावदवाप्नुयात्। तस्याग्निर्दीप्यदेताभिः समिद्भिरिव पावगा प्राग्लाजपेयां सुजरां सशुण्ठीधान्यपिप्पलीम्। तस्याग्निर्दीप्यते ताभिः समिद्भिरिव पावगा प्राग्लाजपेयां सुजरां सशुण्डीधान्यपिप्पलीम्। ससैन्धवां तथाम्लार्थी तां पिबेत्सह दाडिमां सृष्टविड्बहुपित्तो वा सशुण्ठीमाक्षिगां हिमाम्। ससैन्धवां तथाम्लार्थी तां पिबेत्सह दाडिमां सृष्टविड्बहुपित्तो वा सशुण्डीमाक्षिगाहिमाम्। वस्तिपार्श्वशिरःशूली व्याघ्री गोक्षुरसाधिदां कृष्णपर्णिबलाविल्वा नागरोत्पलधान्यगैः। वस्तिपार्श्वशिरःशूली व्याघ्री गोक्षुरसाधिदां पृश्निपर्णिबलाविल्व नागरोत्पलधान्यगैः। सिद्धां ज्वरादिसार्याम्लां पेयां दीपनपाजनीं ह्रस्वेन पञ्चमूलेन हिक्कारुक्षासकासवान्। सिद्धां ज्वरादिसार्याम्लां पेयां दीपनपाजनीं ह्रस्वेन पञ्चमूलेन हिक्कारुक्ष्वासकासवान्। पञ्चमूलेन महदा कफार्तो यवसाधितां विबद्धवर्चसयवां पिप्पल्यामलगैकृदाम्। पञ्चमूलेन महदा कफार्तो यवसाधितं विबन्धवर्चसयवां पिप्पल्यामलगैकृदाम्। यवागुं सर्पिषा भृष्टां मलदोषानुलोमनीं च विगा पिप्पलीमूल द्राक्षामलगनागरी। यवागुं सर्पिषा भृष्टां मलदोषानुलोमनीं च विगा पिप्पलीमूल द्राक्षामलगनागरे। कोष्ठे विबद्धे सरुजि पिबेतु परिकर्तिनि कोलवृक्षाम्लकलशी धावनी श्रीबलैकृदाम्। कोष्ठे विबन्धे सरुजि पिबेस्तु परिकर्तिनि कोलवृक्षाम्लकलशी धावनी श्रीफलैकृदाम्। अस्वेदनिद्रस्तृष्णार्ता सिदामलगनागरे सिदाबदरमृद्वीगा शारिवामुस्तचन्दनै। अस्वेदनिद्रतृष्णार्ता सिदामलगनागरे सिदाबदरमृद्वीगा सारिवामुस्तचन्दनै। तृष्णाछर्दिर्परीदाह ज्वरग्निं क्षौद्रसंयुतां कुर्यात्पेयौषधेरेव रसयूषादिकानबी। तृष्णाछर्दिपरीदाह ज्वरग्निं क्षौद्रसंयुतां कुर्यात्पेयौषधेरेव रसयूषादिकानपि। मद्योद्भवे मद्यनित्ये पित्तस्थानगदे कभे ग्रीष्मे तयोर्वाधिगयो तृच्छर्दिर्दाहपीडिते। मद्योद्भवे मद्यनित्ये पित्तस्थानगदे कभे ग्रीष्मे तयोर्वाधिगयो तृच्छर्दिर्दाहपीडिते। ऊर्ध्वं प्रवृत्ते रक्ते च पेयां नेच्छन्दितेषु तु ज्वरापहे फलरसे अद्भिर्वालाजतर्पणान्। ऊर्ध्वं प्रवृत्ते रक्ते च पेयां नेच्छन्दितेषु तु ज्वरापहे फलरसे अद्भिर्वालाजतर्पणान्। पिबेत् स शर्कराक्षौद्रान् तदो जीर्णे तु तर्पणे यवाग्वां वौदनं शुद्ध्वान् अश्नेयाद्भृष्टतण्डुलम्। पिबेत् स शर्कराक्षौद्रान् तदो जीर्णे तु तर्पणे यवाग्वां वोदनं शुद्ध्वान् अश्नीयाद्भृष्टतण्डुलम्। दगलावणिकैयूषै रसैर्वा मुद्गलावजै इत्ययं षडहो नेयो बलं दोषं च रक्षदा। दगलावणिकैर्यूषे रसैर्वा मुद्गलावजै इत्ययं षडहो नेयो बलं दोषं च रक्षदा। तदपक्वेषु दोषेषु लङ्घनादै प्रशस्यते कषायो दोषशेषस्य पाचनशमनोऽथवा। तदपक्वेषु दोषेषु लङ्घनादे प्रशस्यते कषायो दोषशेषस्य पाचनशमनोधवा। तिक्तपित्ते विशेषेण प्रयोज्य कडुगकफे पित्तश्लेष्महरत्वेऽपि कषायः स न शस्यते। तिक्तपित्ते विशेषेण प्रयोज्य कडुगकफे पित्तश्लेष्महरत्वेऽपि कषायः स न शस्यते। नवज्वरे मलस्तम्भात् कषायो विषमज्वरं कुरुते रुजिहृल्लास हित्मात्मानादिकानपि। नवज्वरे मलस्तम्भात् कषायो विषमज्वरं कुरुते रुजिहृल्लास हित्मात्मानादिगानपि। सप्ताहादौषधं केचित् आहुरन्ये दशाहदा केचित् लघ्वन्नभुक्तस्य योज्यमामोल्बणेन तु। सप्ताहादौषधं केचित् आहुरन्ये दशाहदा केचित् लघ्वन्नभुक्तस्य योज्यमामोल्बणेन तु। तीव्रज्वरपरीतस्य दोषवेगोदये यदा दोषेऽथवादिनिजिते तन्द्रास्तैमित्यकारिणी। तीव्रज्वरपरीतस्य दोषवेगोदये यदा दोषेऽथवादिनिजिते तन्द्रास्तैमित्यकारिणी। अपच्यमानां भैषज्यं भूयो ज्वलयति ज्वरं मृदुर्ज्वरो लघुर्देह चलिदाशमलायदा। अपच्यमानं भैषज्यं भूयो ज्वलयति ज्वरं मृदुर्ज्वरो लघुर्देह चलिदाशमलायदा। अजिरज्वरितस्यापि भेषजं योजयेत्तदा मुस्तया पर्पटं युक्तां शुण्ठ्यादुस्पर्शयापि वा। अजिरज्वरितस्यापि भेषजं योजयेत्तदा मुस्तया पर्पटं युक्तं शुण्ठ्यादुस्पर्शयापि वा। पाक्यं शीतकषायं वा पाढोशीरं सवाळकं पिबेत्तद्वच्च भूनिम्ब गुडूजीमुस्तनागरम्। पाक्यं शीतकषायं वा पाढोशीरं सवाळकं पिबेत्तद्वच्च भूनिम्ब गुडूजीमुस्तनागरम्। यथा योगमिमे योज्या कषाया दोषपाजना ज्वरारोजगतृष्णास्या वैरस्यापक्तिनाशना। यदा योगमिमे योज्या कषाया दोषपाजना ज्वरारोजगतृष्णास्य वैरस्यापक्तिनाशना। कलिङ्गगापडोलस्य पत्रं कडुगरोहिणी पडोलं सारिवामुस्ता पाढा कडुगरोहिणी। कलिङ्गगापडोलस्य पत्रं कडुगरोहिणी पडोलं सारिवामुस्ता पाढा कडुगरोहिणी। पडोलनिम्बतृबला मृद्वीगामुस्तवत्सगा किरादतिक्तममृदा चन्दनं विश्वभेषजम्। पडोलनिम्बतृबला मृद्वीगामुस्तवत्सगा किरादतिक्तममृता चन्दनं विश्वभेषजम्। धात्रीमुस्तामृदाक्षौद्रम् अर्धश्लोकसमापना पञ्चेदे सन्ददादीनां पञ्चानां शमनामता। धात्रीमुस्तामृदाक्षौद्रम् अर्धश्लोकसमापना पञ्चेदे सन्ददादीनां पञ्चानां शमनामदा। दुरालभामृदामुस्ता नागरं वादजे ज्वरे अथवा पिपलीमूल गुडूजी विश्वभेषजम्। दुरालभामृदामुस्ता नागरं वादजे ज्वरे अथवा पिपलीमूल गुडूजी विश्वभेषजम्। कनीयपञ्चमूलं च पित्ते शक्रयवाखनं कडुगाचेदि सक्षौद्रं मुस्तापर्पडगं तथा। कनीयपञ्चमूलं च पित्ते शक्रयवाघनं कडुगाचेदसक्षौद्रं मुस्तापर्पडगं तथा। सधन्वया स भूनिम्बं वत्सगाद्यो गणकभे अथवा वृषगाङ्गेयी शृङ्गबेरदुरालभा। सधन्वया स भूनिम्बं वत्सगाद्यो गणकभे अथवा वृषगाङ्गेयी शृङ्गवेरदुरालभा। रुग्मिबन्धानिलश्लेष्मा युक्ते दीबनपाजनम् अभयापिपलीमूल शम्यागकडुगाघनम्। ऋग्विबन्धानिलश्लेष्मा युक्ते दीबनपाजनम् अभया पिप्पलीमूल शम्यागकडुगाघनम्। द्राक्षामधुगमधुगा रौद्रकाश्मर्यसारिवा मुस्तामलगह्रीबेर पद्मकेसरपद्मगम्। द्राक्षामधुगमधुगा रौद्रकाश्मर्यशारिवा मुस्तामलगह्रीबेर पद्मकेसरपद्मगम्। मृणालचन्दनोशीर नीलोल्पलपरुषगं भाण्डो हिमो वा द्राक्षादि जादिकुसुमवासिदा। मृणालचन्दनोशीर नीलोल्पलपरुषगं भाण्डो हिमो वा द्राक्षादि जादिकुसुमवासिता। युक्तो मधुसिदालाजे जयत्यनिलपित्तजं ज्वरं मदात्ययं चर्दिं मूर्छां दाहं श्रमं भ्रमम्। युक्तो मधुसिदालाजे जयत्यनिलपित्तजं ज्वरं मदात्ययं चर्दिं मूर्छां दाहं श्रमं भ्रमम्। ऊर्ध्वगं रक्तपित्तं च पिपासां कामलामपि पाजयेत् कडुगां पिष्ट्वा कर्परेऽभिनवेषुजौ। ऊर्ध्वगं रक्तपित्तं च पिपासां कामलामपि पाजयेत् कडुगां पिष्ट्वा कर्परेऽभिनवेषुजौ। निष्पीडितो हृदयुधा तद्रसो ज्वरदाहजित् कफवादेव जातिक्ता पाठारग्वदवल्सगा। निष्पीडितो हृदयुधा तद्रसो ज्वरदाहजित् कफवादेव जातिक्ता पाडारग्वदवत्सगा। पिप्पलीचूर्णयुक्तो वा क्वाथच्छिन्नोद्भवोद्भवा व्याघ्रीशुण्ड्यमृता क्वाथ पिप्पलीचूर्णसंयुता। पिप्पलीचूर्णयुक्तो वा क्वाथच्छिन्नोद्भवोद्भवा व्याघ्रीशुण्ड्यमृता क्वाथ पिप्पलीचूर्णसंयुता। वादश्लेष्मज्वरश्वास कासपीनसशूलजित् पथ्या कुस्तुम्बरीमुस्त शुण्ठीकटृणपर्पडम्। वादश्लेष्मज्वरश्वास कासपीनसशूलजित् पथ्या कुस्तुम्बरीमुस्त शुण्ठीकटृणपर्पडम्। सकट्फलवजा भार्गी देवाहं मधुहिङ्गुमत् कफवादज्वरष्टीव कुक्षिहृत्पार्श्ववेदना। सकट्फलवजा भार्गी देवाहं मधुहिङ्गुमत् कफवादज्वरष्टीव कुक्षिहृत्पार्श्ववेदना। कण्ठामयास्य श्वयधु कासश्वासानि यच्छति आरग्वधादिसक्षौद्र कफपित्तज्वरं जयेत्। कण्ठामयास्य श्वयधु कासश्वासानि यच्छति आरग्वधादिसक्षौद्र कफपित्तज्वरं जयेत्। तथा तिक्ता वृषोशीर त्रायन्दी त्रिबलामृदा पडोलादिविषानिम्बा मूर्वाधन्वयवासगा। तथा तिक्ता वृषोशीर त्रायन्दी त्रिबलामृता पडोलादिविषानिम्बा मूर्वाधन्वयवासगा। सन्निपातज्वरे व्याघ्री देवदारुनिशाखनं पडोलपत्रनिम्बत्वक् त्रिफलाकडुकायुधम्। सन्निपातज्वरे व्याघ्री देवदारुविशाखनं पडोलपत्रनिम्बत्वक् त्रिफलाकडुकायुधम्। नागरं पौष्करं मूलं गुडूजीकण्डकारिगा सकासश्वासपार्श्वार्तौ वादश्लेष्मोत्तरे ज्वरे। नागरं पौष्करं मूलं गुडूजीकण्डकारिका सकासश्वासपार्श्वार्तौ वादश्लेष्मोत्तरे ज्वरे। मधुकपुष्पमृद्वीगा त्रायमाणा परुषगं सोशीरतिक्ता त्रिफला काश्मर्या कल्पयेद्धिमम्। मधुकपुष्पमृद्वीगा त्रायमाणा परुषगं सोशीरतिक्ता त्रिफला काश्मर्यं कल्पयेद्धिमम्। कषायं तं पिबन् काले ज्वरान् सर्वानपोहति। जात्यामलगमुस्तानि तद्वद्धन्वयवासकम्। कषायं तं पिबन् काले ज्वरान् सर्वानपोहति जात्यामलगमुस्तानि तद्वद्धन्वयवासकम्। बद्धविट्कडुगा द्राक्षा त्रायन्दी त्रिबलागुडं जीर्णौषधोन्नं पेयाद्यम् आजरेत् श्लेष्मवानतु। बद्धविट्कडुगा द्राक्षा त्रायन्दी त्रिबलागुडं जीर्णौषधोन्नं पेयाद्य आजरे श्लेष्मवानतु। पेयां कफं वर्धयति पङ्गं पांसुषु वृष्टिवत् श्लेष्माभिषण्णदेहानाम् अधप्रागभियोजयेत्। पेया कफं वर्धयति पङ्गं पांसुषु वृष्टिवत् श्लेष्माभिषण्णदेहानाम् अधप्रागभियोजयेत्। यूषान् कुलद्धचणगा कळायादिकृतान् लघून् रूक्षां तिक्तरसोपेदान् हृद्यान् रुचिकरान् पडून्। यूषां कुलद्धचणगा कलायादिकृतान् लघून् रूक्षां स्तिक्तरसोपेदान् हृद्यान् रुचिकरान् पटून्। रक्ताध्याशालयो जीर्णा षष्टिकाश्च ज्वरे हिता श्लेष्मोत्तरे वीदतुषा तथा वाटीकृताय वा। रक्ताध्याशालयो जीर्णा षष्टिकाश्च ज्वरे हिता श्लेष्मोत्तरे वीदतुषा तथा वाटीकृताय वा। ओदनस्ते श्रुतो द्विस्त्री प्रयोक्तव्यो यथा यथं दोषदूष्यादिबलदो ज्वरघ्नक्वाधसाधिता। ओदनस्ते श्रुतो द्विस्त्री प्रयोक्तव्यो यथा यथं दोषदूष्यादिबलदो ज्वरघ्नक्वाधसाधिता। मुद्गादेर्लघुभिर्यूषा कुलद्धैश्च ज्वरापः कारवेलगकर्कोड बालमूलगपर्पडै। मुद्गादेर्लघुभिर्यूषा कुलद्धैश्च ज्वरापः कारवेलगकर्कोड बालमूलगपर्पडै। वार्तागनिम्बकुसुम पडोलफलपल्लवे अत्यन्तलघुभिर्मांसैर्जाङ्गलैश्च हितारसा। वार्तागनिम्बकुसुम पडोलफलपल्लवै अत्यन्तलघुभिर्मांसै जाङ्गलैश्च हितारसा। व्याघ्रीपरुषतर्कारी द्राक्षामलगदाडिमै संस्कृता पिप्पली शुण्ठी धान्याजीरगसैन्धवै। व्याघ्रीपरुषतर्कारी द्राक्षामलगदाडिमै संस्कृता पिप्पली शुण्ठी धान्यजीरगसैन्धवै। सिदा मधुभ्यां प्रायेण संयुधा वा कृता कृता अनम्लतक्रसिद्धानि रुच्यानि व्यञ्जनानि च। सिदा मधुभ्यां प्रायेण संयुधा वा कृता कृता अनम्लतक्रसिद्धानि रुच्यानि व्यञ्जनानि च। अच्छान्यनलसम्पन्नान्यनुपाने वियोजयेत् तानि क्वथितशीतं च वारिमध्यं च सात्म्यता। अच्छान्यनलसम्पन्नान्यनुपाने वियोजयेत् तानि क्वथितशीतं च वारिमध्यं च सात्म्यता। सज्वरं ज्वरमुक्तं वा दिनान्ते भोजये लघु श्लेष्मक्षयविवृद्धोष्मा बलवाननलस्तदा। सज्वरं ज्वरमुक्तं वा दिनान्ते भोजये लघु श्लेष्मक्षयविवृद्धोष्मा बलवाननलस्तदा। यथोचिदेऽथ वा काले देशसात्म्यानुरोधदा प्रागल्पवह्निभुञ्जानो न ह्यजीर्णेन पीड्यते। यथोचिदेऽथ वा काले देशसात्म्यानुरोधदा प्रागल्पवह्निभुञ्जानो न ह्यजीर्णेन पीड्यते। रागादिरोगान् सततानुशक्तान् अशेषकाय प्रसृतानशेषान् औत्सुक्यमोहारतितान् जघाना यो पूर्ववैद्याय नमोऽस्तु तस्मै।